सरस्वती तिष्ठन् जानी मो जगति सरप्रणयिनी त्वं मन्दहासप्रभा श्रीकामाक्षी सरोजनीम भिनवा एषा सर्वदा आसे पशुपते रभ्येत सम्पुल्यता तन्द्रालुस्तदभाव एव तनुते तद्वै परित्यक्रमम् यान्ति लोहैः यान्ति लोहितमानमप्रतटिनी दातु तिमाली किरणे में खावली सारधी बिंबो सत्यों चुंबन कला चोड़ाया ते कामाक्षी स्मितरोचिशा समध्यां आरोढ़ुमां कामश्ती श्रीकामाक्षी मुकेन्दुभूषणमिदं मन्दस्मितं तावक नेत्रानन्दकरं तदाहि मकरो गच्छेद्यथातिग्मता सीतं देवि तदा सन्ता च तथां यथा मलिनतां दत्ते च मुक्ता त्वन्मन्दस्मितमञ्जरीं प्रसुमरां कामाक्षि चन्द्रातपं सन्तः सन्ततमामनं तल्लक्षणं लक्ष्यते अस्माकं न दुनोति तापकमधिकं दुनोतिनाप्यान्तरम् द्वान्तं तत् खलु दुःखिनो वयमिदं केनीतिनो विद्महि सम्रस्य प्रणय चेता चन्द्रकिशोरशेखरमणिः कामाक्षिरागेणते बन्धूकप्रसव श्रियं जितवतो वंही असीतादृशी बिम्भोस्तस्य रुचिं निरस्य हि सद् ज्योस्वा वयस्यायति मुक्तान्यां परिमोचनं विदत तत्तस्तत्प्रीतिनिष्पादिनी भूयो धूरत तन्वति उद्भूतस्य जनान्तरादविरतं तद्धूरतां चेत् कामाक्षि स्मितमञ्जरी तव पदं कम्भोस्तु रामस्मृते श्रीकामाक्षि तव स्मितज्युति झुङ्गि पश्यन्तोऽपि निरन्तरं सुविमलम् ण्डले लोकं हासयितुं किमर्थमनिशं प्राकास्य मातन्वते मन्दाक्षं विरहय्य मङ्गलतरं मन्दारचन्द्रादयः क्षीराप्तेरपि सै किञ्चिद्भिदा ब्रूमहे एकस्मै पुरुषाय देभि सदतो लक्ष्मी कदाचित् पुरा सर्वेभ्योऽपि तदात्यसौ तु सततं लक्ष्मीं च वागेश्वरी श्रीकांचीपुरत्नदीपकलिके तान्येवमेकात्मसे चाकोराणपुराणि देवसुतरां धन्यानि मन्यामहे कम्पातीरमुकुटुम्बचक्रमकला चुञ्चूनि चुञ्चुपुटै कम्पातीरकुटुम्बचंक्रमकला चुञ्चूनि चुञ्चुपुटै नित्यं ज्ञानि तव स्मदेन्दुमह सा आस्वादमातन्वती शैत्यप्रक्रममाश्रितोऽपि न जाढ्यप्रधां धूनयन् नैर्मल्यं परमं गतोऽपि गिरिशं रागाकुलं चारयन् लीलापुरःसरोऽपि सततं वाचं प्रीणयन् समुल्लासः कथं वण्यते श्रोणीचलमेकलामुखरितं लीनागतं नन्थरं भ्रूवल्लीचलनं कटाक्षवलनं मन्दाक्षिवीक्षाचरणम् याद्वैदध्यमुखेन मन्मधरिपुं सम्मोहयं क्यं जसा श्रीकामाक्षी श्रीकामाक्षी तव स्मिताय तस्मै नमस्कुर्महे